ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सह सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्।
प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि
धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सत् सर्ववर्ण्यं भर्गो देवस्य
धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो
भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य पितर्वर्ण्यं
सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुः सर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः
तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ
स्वः तत्सर्वं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्।
प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो
यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि
धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तस्य पितृवर्ण्यं भर्गो देवस्य
देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अम्भुर्वः स्वः तत्सवितुर्वर्ण्यं
वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्
तत्सवितुर्वण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात् ॐभुर्वस्वः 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 तत्सवितुर्वण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात् ॐभुर्वस्वः
तत्सवितुर्वर्ण्यं भर्गोदेवस्य धीमहि धियो यो नः प्रचोदयात्
प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम्भुर्व स्वः तत्सवितुर्वर्ण्यं भर्गो देवस्य धीमहि धियो यो नः
प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अम्भुर्व स्वः तस्य पितृवर्ण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्।